अभिवादे, अहमस्मि नारायणदत्त मिश्रः। अत्र भवताम् अत्र भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणेस्मिन्। अथ वार्ताः। गोरखपुर संसदीय क्षेत्रतः पंचकृत्वः सांसदो योगी आदित्यनाथः ह्यः उत्तरप्रदेशस्य एकविंशो मुख्यमंत्री समभूत्। उत्तरप्रदेशस्य राज्यपालेन रामनाईकेन लखनऊस्थे स्मृत्युपवने समायोजिते भव्यसमारोहे असौ मुख्यमंत्रिपदाय प्रतिज्ञापितः। मुख्यमंत्रिणं योगी आदित्यनाथं समेत्य उपमुख्यमंत्रित्वेन केशवप्रसादमौर्य डॉक्टर दिनेशशर्माणौ अपि अत्रावसरे पदगोपनीयतायै शपथं गृहीतवन्तौ। एतदतिरिच्य अन्ये चतुश्चत्वारिंशत् संख्याकाः विधायकाः अपि विविधस्तरीय मंत्रिपदव्यै शपथं गृहीतवन्तः। साम्प्रतम् उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः पदगोपनीयता प्रतिज्ञास्वीकरणात् परं समाहूते स्वीये प्रथमे संवाददातृसम्मेलने समुद्घुष्टवान् यत् उत्तरप्रदेशस्य द्रुततरो विकासः तदीय प्रशासनस्य मुख्यं लक्ष्यं स्यात्, यत्र न कश्चिदपि समुदायः समूहो वा कथमपि वञ्चयिष्यते। असौ सबलमिदं स्मारितवान् यत् भाजपादलीये घोषणापत्रे यत्किमपि प्रतिज्ञप्तमासीत् तत्सर्वमेव प्रपूरयितुं नवसङ्घटितं प्रशासनं सर्वतः समुद्यतं स्यात् इति। प्रधानमन्त्रिणा नरेन्द्रमोदिना समुदीरितं यत् प्रशासनद्वारा राष्ट्रम् अन्ताराष्ट्रियस्तरे रत्नाभूषणव्यवसायकेन्द्रत्वेन प्रख्यापयितुं सन्ततम् अवधीयते। तेन ह्यः नवदिल्लीतः दृश्यश्रव्याधारिसमुपवेशनतन्त्रम् उपाश्रित्य मुम्बईनगरे आयोजितम् अन्ताराष्ट्रियरत्नाभूषणसम्मेलनं सम्बोधितम्। स्वीयसम्बोधने तेन सबलमिदं प्रतिपादितं यत् मेक् इन् इण्डिया, स्किल् इण्डिया अर्थात् निर्माणम् अधिभारतं, दक्षतायुक्तं भारतम् इत्यादि प्राशासनिकैः नवोन्मेषपरैः कार्यक्रमैः आराष्ट्रं यस्मै परिवर्तनसमानयनाय अभिकङ्क्षितं वर्तते, तेष्वेव अन्यतमं रत्नाभूषणक्षेत्रमपि चकास्ति। अखिल भारतीय जाटारक्षण संघर्ष समित्या अद्य प्रभृति दिल्ल्यां समारप्स्यमानं आन्दोलनं स्थगितम्। मुख्यमंत्रिणा मनोहरलालेन केन्द्रीय मंत्रिभ्यां पीपी चौधरी, चौधरी वीरेन्द्र सिंहाभ्यां सह जाट नेत्रीणां समुपवेशनात् परं आन्दोलन स्थगनस्य निर्णयोऽयं गृहीतः। आरक्षणमभिलक्ष्य जाट याचनायाः स्वीकारे सति साम्प्रतं शान्ति सद्भावयुता परिस्थितिः स्यात् इति अनुमीयते। संयुक्तराज्यामेरिकीय प्रशासनस्य सा अभियाचना तत्रत्य संघीय न्यायाधीशेन निरस्ता, या राष्ट्रपति डोनाल्ड ट्रम्प समुद्घुष्टां विविध मुस्लिम राष्ट्राणां यात्राम् अवरोधयति। संघीय न्यायाधीश विनिर्णयानुसारं राष्ट्रपतेः एतदादेशस्य स्वीकृति प्रख्यापनम् अपूरणीय क्षतिकरमेव स्यत्स्यति। सम्प्रति द्रुतवार्ताः। राष्ट्रपति प्रणब मुखर्जी गतदिने बिहारे राजगीरे बौद्ध धर्म विषयक अन्ताराष्ट्रिय सम्मेलनस्य समापन सत्रं सम्बोधितवान्। सम्मेलने अस्मिन् पञ्चत्रिंशत् देशानां प्रतिभागिभिः सहभागित्वं निर्व्यूढम्। हिमाचल प्रदेशे शिमलायां डिजिधन मेलकं समायोजितम्। केन्द्रीय स्वास्थ्य मन्त्री जेपी नड्डा मेलके अस्मिन् मुख्यातिथित्वेन उपस्थितो अवर्तत। एकस्मिन् ऐतिहासिक निर्णये पंजाब मंत्रिमंडलेन शासकीय वृत्तिषु महिलाभ्यः प्रतिशतं 33% मितं आरक्षणं प्रदातुं निर्णीतम्। गतदिने पंजाब मुख्यमंत्रिणः कैप्टन अमरिंदर सिंहस्य अध्यक्षे सम्पन्ने मंत्रिमंडलस्य उपवेशने निर्णयोऽयं विहितः। पाकिस्तानस्य विदेश मन्त्रालयेन इदं पुष्टीकृतं यत् दिल्ल्याः हजरत निजामुद्दीन दरगाह इति प्रार्थनास्थलात् विलुप्तं भारतीय सूफीद्वयं कराचीं सम्प्राप्तम्। अद्य एतौ भारतं प्रत्यागमिष्यति। मणिपुरे संयुक्त नगा परिषदा 300+ दिवसेभ्यः प्रवर्तितम् आर्थिक पिधानान्दोलनं गतरात्रौ अपाकृतम्। मणिपुरस्य नूतन प्रशासनस्य प्रतिनिधिभिः सह नगा नेतॄणां मेलनस्य अनन्तरं निर्णयोऽयं विहितः। मणिपुरस्य राज्यपालेन नजमा हेप्तुल्ला वरेया भाजपा विधायक वी हंग खलियानः मणिपुरस्य विधानसभायाः अस्थायी अध्यक्षत्वेन नियुक्तः। भाजपा सन्नीतं प्रशासनम् अद्य स्वीय बहुमतं प्रमाणयिष्यति। पेरुदेशे प्रबलवृष्टिकारणात् न्यूनातिन्यूनं 260 जनाः मृताः, भूयोऽपि 70,000 जनाः गृहविहीनाः सञ्जाताः। दुष्प्रभावितेषु क्षेत्रेषु आपत्कालः घोषितः। सिन्धुजलसन्धिम् अधिकृत्य अद्य भारतपाकिस्तानयोर्मध्ये सम्भाषणम् अनुष्ठास्यते। भारतस्य सिन्धुजलायुक्तः विदेशमन्त्रालयस्य अधिकारिणश्च वार्षिकसम्मेलने अस्मिन् सहभागित्वं निर्वक्ष्यन्ति। पाकिस्तान राष्ट्रपतिना ममून हुसैनेन हिन्दू विवाहादिनियमः अभिस्वीकृतः, अनेन अल्पसंख्यक विवाहेभ्यः वैधानिक मान्यता अधिगम्यते।
रांची क्रिकेट निकष स्पर्धायां भारतेन द्वापञ्चाशदधिकैकशत धावनाङ्कानाम् अग्रेसरत्वम् अधिगतम्। त्र्यधिक षट्शत धावनाङ्कान् समर्ज्य भारतेन पर्याय समाप्तेः घोषणा विहिता। एतत् वार्ता संस्करणं सम्पद्यते अधुना। अभिनव वार्ताः समादाय पुनः समुपस्थास्यामः। भूयात्तावत् शुभं मङ्गलम्।